नमस्कार। ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। एकर जस्ट प्रीवियस कम्युनिकेशन रे हम डिस्कस करत रहन the best of the best. ଆଉ हम से ଜାଗାରେ हमर डिस्कशन ला कंप्लीट करे रहन, जेने कि फूल विषय हम डिस्कस करे रहन, भल एजुकेशनल इंस्टीट्यूट विषय डिस्कस करे रहन, बड़ वैज्ञानिक मान ଉପରେ डिस्कस करे रहन। सेनु हम सेला कोरिलेट करबार लगी जात हन। भगवान उनकर निजर स्वरूप ला दशम अध्याय रे अर्जुन ला केंता कहिन है। इला स्टार्ट होई से 19 नंबर श्लोकरु, जेने कि भगवान उनकर स्वरूप विषय रे अर्जुन ला कहिन है। हन्त ते कथयिष्यामि दिव्या ह्यात्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे। अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहम् आदिश्च मध्यं च भूतानामन्त एव च। आदित्यानाम् अहं विष्णुर्ज्योतिषां रविरंशुमान् मरीचिमरुतामस्मि नक्षत्राणाम् अहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेशो यक्षरक्षसां वसूनां पावकश्चास्मि मेरुशिखरिणामहं पुरोधसां च मुख्यं मा विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्मेकमक्षरं यज्ञानां जपो यज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैःश्रवसमश्वानां विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानाम् अहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि गन्धर्वः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणजादसामहं पितॄणाम् अर्यमा चास्मि यमः संयमतामहं प्रह्लादश्चास्मि दैत्यानां कालः। त्रायतामहम्। मृगाणां च मृगन्द्रोहं वैनतेयश्च पक्षिणाम्। पवनः पवतामस्मि रामशस्त्रभृतामहम्। झषाणां मकरश्चास्मि स्रोतसामस्मि जाह्नवी। सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन। अध्यात्मविद्या विद्यानां वादः प्रवदतामहम्। अक्षराणाम् अकारोऽस्मि द्वन्द्वः सामसिकस्य च। अहमेवाख्ययः कालो धाताहं विश्वतो मुखः। मृत्युः सर्वहराश्चाहम् उद्भवश्च भविष्यताम्। कीर्तिः श्रीवार्चनारीणां स्मृतिर्मेधा धृतिः क्षमा। बृहत्साम तथा साम्नां गायत्री छन्दसामहम्। मासानां मार्गशीर्षोऽहम् ऋतूनां कुसुमाकरः। द्यूतं छलयतामस्मि तेजस्तेजस्विनामहम्। जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहम्। वृष्णीनां वासुदेवस्मि पाण्डवानां धनञ्जयः। मुनीनामप्यहं व्यासः कवीनामुशना कविः। दण्डो दमयतामस्मि नीतिरस्मि जिगीषताम्। मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम्। यच्चापि सर्वभूतानां बीजं तदहमर्जुन। न तदस्ति विना यस्यान् मया भूतं चराचरम्। नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप। एष तुद्देशतः प्रोक्तो विभूतिर्विस्तरो मया। यद्यद् विभूतिमत्सत्त्वं श्रीमदुर्जितमेव वा। तद्देवावगच्छत्वं मम तेजोंससम्भवम्। अथवा बहुनैतेन किं ज्ञातेन तवार्जुन। विष्टभ्याहमिदं कृत्स्नम् एकांशेनो स्थितो जगत्। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे विभूतियोगो नाम दशमोऽध्यायः। ॐ श्री परमात्मने नमः। 20 ନମ୍ବରରୁ 40 ନମ୍ବର ଶ୍ଲୋକ, ବିଭୂତି ଯୋଗ, ଦଶମ ଅଧ୍ୟାୟ। ଭଗବାନ ନିଜେଲା ବର୍ଣ୍ଣନା କରିନେ, ତାରପରେ ଅର୍ଜୁନ ଫେର ଥରେ ଭଗବାନଲା ପ୍ରଣିପାତ ହୋଇକେ। कहिसे जे जानला मय एखन सुने सेला ଥରେ ଦର୍ଶନ କରେଲ ପାରି ହଙ୍କା। ଆଉ ଶ୍ରୀକୃଷ୍ଣ ଭଗବାନ ଯିଏକି ଅର୍ଜୁନଲା ବହୁତ ଭଲ ପାତ ରହିନ୍, ସେ ଉଙ୍କର ବିଶ୍ୱରୂପ ଦର୍ଶନ କରେ, ଯେନ୍ଲା କି ଏକାଦଶ ଅଧ୍ୟାୟରେ ବର୍ଣ୍ଣନା କରାହୋଇছে। କହିବାର ମତଲବ ହତେ ଯେ ବିଭୂତି ଯୋଗରେ ହିଁ the best of the best ଶ୍ଲୋକ ଗୁଡ଼ାକ ଡେସ୍କ୍ରାଇବ୍ କରାହୋଇছে ଆଣ୍ଡ ଭଗବାନ ଶ୍ରୀକୃଷ୍ଣଙ୍କ ସ୍ୱମୁଖରୁ ସେଲା ହାମ୍ ଜାନିଲ ପାରଥନ୍, ଶୁନିଲ ପାରଥନ୍। सो आज के लगी अतकी। फिर नेक्स्ट कम्युनिकेशन रे हम गीता आरंभ करबो आउ गीताला हम केन आरंभ करबो, केनता आरंभ करबो, सेला विचार करबो। एतकी बेल तक मैं विदाई लेता हूँ। नमस्कार।